आदिनाथ भगवान की जय। भक्तामर प्रणत मौल मणि प्रभाण मुद्योतकम दलित पाप तमो वितानम प्रणम जिन पाद युगम युगादा वालम वनम भव जले पतताम जनाना संस्तुता सकल वाङ्मय तत्वबोधा दुद्भूत बुद्धि पटुभि सुरलोकनाथ स्तोत्रै जगत्रितय चेत हरैरोदारैः स्तोष्ये किलाह्यमपि तं प्रथमं जिनेन्द्रम् बुद्ध्या विनापि विबुधार्चित पादपीठ स्तोतुं समोद्यत मतिर्विगतत्र पोहम् अलं विहाय जलसंस्थितमिन्दुबिम्ब मन्याकैक्षति जनः सहसा गृहीतुं वक्तुं गुणान् गुणसमुद्र शशांक कांतान् कस्ते क्षमा सुरगुरु प्रतमापि बुद्ध्या पान्तकाल पवनोद्धत नक्रचक्रम् को वा तरितुमलबम्बुनिधिं भुजाभ्यां सोऽहं तथापि तव भक्ति वसान्मुनीश कर्तुस्तुवं विगतशक्तिरपि प्रवक्तः प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रं नाभेति किं निजशिशोपरि पालनार्थम् अल्पसुतं सुतवतां परिहासधाम त्वद्भक्तिरेव मुखरी कुरुते बलान्मां यत् कोकिलाः किलमधौ मधुरं विरौति तच्छ्राम्रचारुकलिका निकरैकहेतु तत्संस्तवेन भवसन्तति सन्निबद्धं पापं क्षणाक्षयमुपैत शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमासु सूर्यांशु भिन्नमेव सार्वर मन्धकारम् मत्वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधयापि तव प्रभावात् चेतो हरिष्यति सतां नलिनीदलेषु मुक्ताफलद्युतिमुपैत ननुदबिन्दु आस्तातवस्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगता दुरतानि हन्ति दूरे सहस्रकिरणः कुरुते पूर्वैव पद्माकरेषु जलजा अनविकास भांजी अत्यद्भुतं भुवन भूषण भूतनाथ भूतै गुणै
भुवि भवन्तमविष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्यासतं यः नात्मसमं करोति दृष्ट्वा भवन्तमनिमेष विलोकनीयम् नान्यत्र तोषमुपयाति जनस्य चक्षुः पीत्वा पयः शशिकराद्युतिदुग्धसिन्धो क्षारं जलं जलनिधि रसितुं कैक्षे शान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु ते प्रणवा पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति वक्त्रं कतेशुरनरो रगनेत्रहारी निःशेष निर्जित जगत्त्रतितयोपमानं बिम्बं कलङ्कमलिनं क्व न साकरस्य यद्वासरे भवति पाण्डुपलाशकल्पं सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रितास्त्रिजगदीश्वरनाथमेकं कस्तान् वारयति संचरतो यथेष्टं चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गं कल्पान्तकालमरुता चलिता चलेन किं मन्दराद्रिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाशः नास्तं कदाचिदुपयासि नाराहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति नाम्भोधरोदरनिरोध महाप्रभावा सूर्यातिशाय महिमासि मुनीन्द्रलोके नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानां बिभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगत्पूर्वशशाङ्गबिम्ब किं सर्वरीषु शशिनान्यविवस्वता वा यस्मान्मुखेन्दुदलिते सुतमासु नाथ निष्पन्नसालवनसालनिजीवलोके कार्यं के यज्जलधरै
जलभारनं रहि ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरा दिशु नायकेषु तेजो महामणिषु याति यथा महत्त्वं नैवं तु काच सकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव द्रष्टा दृष्टिषु येषु हृदयं त्वयि तोषमेति किं वीक्षतेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं तदुपमं जननी प्रसूता सर्वादिशो ददति भानि सहस्ररश्मिं प्राचेव दिग्जनयते स्फुरदंशुजालं त्वमामनन्ति मुनयः परमं पुमांस मादित्यवर्णममलं तमसः पुरस्तात् तामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्या सेवः शिवपदस्य मुनीन्द्रपन्था त्वामाव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्ध्यास्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनात्रय शङ्करत्वात् धातासि धीरशिवमार्ग विधिर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिनभवो दधिशोषणाय को विस्मयोऽत्र यदि न अमगुणैरशेषैस्त्वं संसतो नरावकाशतया मुनीश दोषैरुपात्य विबधाश्रयजातगर्भै स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि उच्चैरशोकतरुसंसृतमोन्मयूख मा भाति रूपममलं भवतो नितान्तं स्पष्टोल्लसत्किरणमस्ततमोवितानं बिम्बं रविरिव पयोधर पार्श्ववर्ती सिंहासने मणिमयूखशिखा विचित्रे बिभ्राजते तव वपुः
कनकावदातं बिम्बं वियद्विलसदंशुलतावितानं तुङ्गोदयादृशरसीव सहस्रस्मिः कुन्दावदात चलचामर चारुशोभं बिभ्राजते तव वपुः कलधौतकान्तम् उद्यच्छ साङ्कशुचिनिर्झरवारिधार मुच्चैस्तटं शूरगिरेरिव शातकौम्भं छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकरजालविभ्रद्धशोभं प्रख्यापयात्रिजगतः परमेश्वरत्वं गम्भीरताररवपूरितदिग्विभागस्तैलोकलोकशुभसङ्गम भूतिदक्षः सद्धर्मराज जय घोषण घोषकासन के धुंद विर्धुनतिते यश प्रवादी मंदार सुंदर नमेरु सोपारिजात संतान कादि कुसुमोत्कर वृष्टिरुद्घा गंधोद बिंदु शुभ मंद मरुत्प्रपातः दिव्या देवाः पतते वचसां ततिर्वा शुम्भत्प्रभावलय भूरिभिभाविभूस्ते लोकत्रये धुतिमतां धुतिमाक्षपन्ति प्रोद्यद्देवाकर निरन्तर भूरि संख्या दीप्त्या जगत्यपि निशामपि सोम सौम्यं स्वर्गापवर्ग गम मार्ग विमार्गणिष्टः सद्धर्म तत्व कथनैक पटोस्त्रिलोक्या दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणै प्रियोज्यः उन्निन्द्र हेम नव पंकज पुंज कांति पर्युल्लसन्नख मयूख शिखाभिरामो पादौ पदानि तव यत्र जिनेन्द्र दत्तः पद्मानि तत्र विबुधा परिकल्पयन्ति यथ्यं यथा तव विभूतिरभुज्जिनेन्द्र धर्मोपदेशन विधौ न तथा परस्य यादृक्प्रभादिनकृताः प्रहतान्धकारा तादृक्कृतो ग्रहगणस्य विकासनोऽपि सचेतन्मदाविलविलोलकपोलमूल मत्यद्भिर्मद्भिर्मरनाद
बिभ्रद्धकोपम् ऐरावताभमभिमुद्यतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानां भिन्नेभिकुम्भगलदोज्ज्वल शोणिताक्त मुक्ताफलप्रकरभूषित भूमिभागः बद्धकृमः क्रमगतं हरणाधिपोऽपि नाक्रामतिक्रमयोगाचल संसृतं ते कल्पान्तकालपवनोद्धतवर्णिकल्पम् दावानलं ज्वलितमोज्ज्वलमुस्फुलिङ्गं विश्वं जिगास्वमेव सम्मुखमापतन्तम् त्वन्नाम कीर्तनजलं शमयत्यशेषम् रक्तेक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणनमोत्फणमापतन्तम् आक्रामतिक्रमयोगेण निरस्तशङ्कस्त्वन्नाम नागदमिनि हृदयस्य पुंसः वल्गतुरङ्गगजगर्जित भीमनाद माजौ बलं बलवतामपि भूपतीनाम् उद्यद्देवाकरमयूखशिखापविद्धम् त्वत्कीर्तनातमयवा शुभधामुपैति कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुर योद्धभीमे युद्धे जयं विजित दुर्जय जेयपक्षात् त्वत्पादपङ्कजवना शृणयो लभन्ते अम्भोनिधौ क्षुभितभीषण नक्रचक्र पाठीन पीठभयदो र्वणवाडवाग्नौ रङ्गतरङ्गशिखरास्थितयानपात्रास्त्रासं विहाय भवता स्मरणाद्विर्जन्ति उद्भूतभीषणजलोदर वारभोग्ना शोच्यां दशामुपगता च्युतजीविताशा त्वत्पादपङ्कजरजो मृतदिग्धदेहा मर्त्या भवन्ति मकरध्वज तुल्यरूपः आपादकण्ठमुरुशङ्खलवेष्टिताङ्गः गाढं बृहन्नगडकोटि निगृष्टजङ्घा त्वन्नाम मन्त्रमनिशं मनुजा स्मरन्तः सद्या स्वयं विगतवन्दभया भवन्ति मत्तदुपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारधिमहोदर वन्दनोत्थं तस्यासु नाशमुपयाति भयं भियेयो
स्थावकंस्तमिमं प्रतिमानधीते स्त्रोत्सर्जं तव जिनेन्द्रगुणैर्निर्बद्धम् भक्त्या मया विविधवर्ण विचित्रपुष्पान् धत्ते जनो यः कण्ठगतामजस्रम् तं मानतुङ्गमवशा समुपेतलक्ष्मी।